अकारान्तः पुंलिङ्गः रामशब्दः। रामः रामौ रामाः रामं रामौ रामान् रामेण रामाभ्यां रामैः रामाय रामाभ्यां रामेभ्यः रामात् रामाभ्यां रामेभ्यः रामस्य रामयोः रामाणां रामे रामयोः रामेषु हे राम हे रामौ हे रामाः। आकारान्तः स्त्रीलिङ्ग रमा शब्दः। रमा रमे रमाः रमां रमे रमाः रमया रमाभ्यां रमाभिः रमायै रमाभ्यां रमाभ्यः रमायाः रमाभ्यां रमाभ्यः रमायाः रमयोः रमाणां रमायां रमयोः रमासु हे रमे हे रमे हे रमाः। अकारान्तः नपुंसकलिङ्ग फलशब्दः। फलं फले फलानि फलं फले फलानि फलेन फलाभ्यां फलैः फलाय फलाभ्यां फलेभ्यः फलात् फलाभ्यां फलेभ्यः फलस्य फलयोः फलानां फले फलयोः फलेषु हे फल हे फले हे फलानि। ईकारान्तः स्त्रीलिङ्ग नदी शब्दः। नदी नद्यौ नद्यः नदीं नद्यौ नदीः नद्या नदीभ्यां नदीभिः नद्यै नदीभ्यां नदीभ्यः नद्याः नदीभ्यां नदीभ्यः नद्याः नद्योः नदीनां नद्यां नद्योः नदीषु हे नदी हे नद्यौ हे नद्यः। इकारान्तः पुंलिङ्ग कविशब्दः। कविः कवी कवयः कविं कवी कवीन् कविना कविभ्यां कविभिः कवये कविभ्यां कविभ्यः कवेः कविभ्यां कविभ्यः कवेः कव्योः कवीनां कवौ कव्योः कविषु हे कवे हे कवी हे कवयः। उकारान्त पुंलिङ्ग साधुशब्दः। साधुः साधु साधवः साधुं साधु साधून् साधुना साधुभ्यां साधुभिः साधवे साधुभ्यां साधुभ्यः साधोः साधुभ्यां साधुभ्यः साधोः साध्वोः साधूनां साधौ साध्वोः साधुषु हे साधो हे साधु हे साधवः। दकारान्तः त्रिलिङ्ग अस्मत्शब्दः। अहम् आवां वयं मां मा आवां नो अस्मान्नः मया आवाभ्याम् अस्माभिः मह्यं मे आवाभ्यां नो अस्मभ्यं नः मत् आवाभ्याम् अस्मत् मम मे आवयोः नौ अस्माकं नः मयि आवयोः अस्मासु। दकारान्तः त्रिलिङ्ग युष्मद्शब्दः। त्वं युवां यूयं त्वां त्वा युवां वां युष्मान् वः त्वया युवाभ्यां युष्माभिः तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः त्वत् युवाभ्यां युष्मत् तव ते युवयोः वां युष्माकं वः त्वयि युवयोः युष्मासु। दकारान्तः पुंलिङ्ग तत्शब्दः। सः तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां
तस्मिन् तयोः तेषु दकारान्तः स्त्रीलिङ्ग तत्शब्दः सा ते ताः तां ते ताः तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्यां तयोः तासु दकारान्तः नपुंसकलिङ्ग तत्शब्दः तत् ते तानि तत् ते तानि तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु मकारान्तः पुंलिङ्गः किं शब्दः कः कौ के कं कौ कान् केन काभ्यां कैः कस्मै काभ्यां केभ्यः कस्मात् काभ्यां केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु मकारान्तः स्त्रीलिङ्ग किं शब्दः का के काः कां के काः कया काभ्यां काभिः कस्यै काभ्यां काभ्यः कस्याः काभ्यां काभ्यः कस्याः कयोः कासां कस्यां कयोः कासु मकारान्तः नपुंसकलिङ्ग किं शब्दः किं के कानि केन काभ्यां कैः कस्मै काभ्यां केभ्यः कस्मात् काभ्यां केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु दकारान्तः पुंलिङ्ग एतत् शब्दः एषः एतौ एते एतं एतौ एतान् एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु दकारान्तः स्त्रीलिङ्ग एतत् शब्दः एषा एते एताः एताम् एते एताः एतया एताभ्याम् एताभिः एतस्यै एताभ्याम् एताभ्यः एतस्याः एताभ्याम् एताभ्यः एतस्याः एतयोः एतासाम् एतस्याम् एतयोः एतासु दकारान्तः नपुंसकलिङ्ग एतत् शब्दः एतत् एते एतानि एतत् एते एतानि एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु अकारान्तः पुंलिङ्ग सर्वनाम सर्वशब्दः सर्वः सर्वौ सर्वे सर्वं सर्वौ सर्वान् सर्वेण सर्वाभ्यां सर्वैः सर्वस्मै सर्वाभ्यां सर्वेभ्यः सर्वस्मात् सर्वाभ्यां सर्वेभ्यः सर्वस्य सर्वयोः सर्वेषां सर्वस्मिन् सर्वयोः सर्वेषु अकारान्तः नपुंसकलिङ्गः सर्वनाम सर्वशब्दः सर्वं सर्वे सर्वाणि सर्वं सर्वे सर्वाणि सर्वेण सर्वाभ्यां सर्वैः सर्वस्मै सर्वाभ्यां सर्वेभ्यः सर्वस्मात् सर्वाभ्यां सर्वेभ्यः सर्वस्य सर्वयोः सर्वेषां सर्वस्मिन् सर्वयोः सर्वेषु आकारान्तः स्त्रीलिङ्ग सर्वनाम सर्वा शब्दः सर्वा सर्वे सर्वाः सर्वां सर्वे सर्वाः सर्वया सर्वाभ्यां सर्वाभिः सर्वस्यै सर्वाभ्यां सर्वाभ्यः सर्वस्याः सर्वाभ्यां सर्वाभ्यः सर्वस्याः सर्वयोः सर्वासां सर्वस्यां सर्वयोः सर्वासु मकारान्तः
पुंलिङ्ग इदं शब्दः अयम् इमौ इमे इमम् इमौ इमान् अनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः एषाम् अस्मिन् अनयोः एषु मकारान्तः स्त्रीलिङ्ग इदं शब्दः इयम् इमे इमाः इमाम् इमे इमाः अनया आभ्याम् आभिः अस्यै आभ्याम् आभ्यः अस्याः आभ्याम् आभ्यः अस्याः अनयोः आसाम् अस्याम् अनयोः आसु मकारान्त नपुंसकलिङ्ग इदं शब्दः इदम् इमे इमानि इदम् इमे इमानि अनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः एषाम् अस्मिन् अनयोः एषु